तदा वारायश्चैव इन्द्राणि चामुण्डा सप्तमात्रिका गौरी गणपति देवता सप्तमात्रिकदेवताय नमः नानाविधपरिमलपत्रपुष्पार्चनैः पूजयामि अगरबत्ती मैच बॉक्स कॉल ना नानाविधपरिमलपत्रपुष्पं समर्पयामि दुर्गा परमेश्वर्यै नमः गौर्यै नमः धूपमाग्रापयामि वनस्पतिर्भवेर्विभेर् नानागन्धैषु सम्मिलम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् सुगन्धं गुग्गिलोमेतं सुमनोहरम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाग्रापयामि धूपदीपानन्तरं नैवेद्यं निवेदयामि गोधूमपिष्टसपादनैवेद्यं नारिकेलफलनैवेद्यं అప్పు వాటర్ కూడా ఇవ్వాలి ఇక్కడ ఉన్నాయి ఇగో ఇక్కడ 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 అదైతే కొబ్బరి నీళ్ళు गोधूमपिष्टसपादनैवेद्यं नानारकफलऋतुकालोद्भवितफल नारिकेल गोधूमपिष्टसपादनैवेद्यं निवेदयामि ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ प्राणाय स्वाहा ॐ बाणाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ धाराय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा महाकाली महालक्ष्मी महागणपति महागौरी दुर्गा परमेश्वर्यै नमः नैवेद्यं निवेदयामि नमस्कारान् समर्पयामि मङ्गलनीराञ्जनदीपं दर्शयामि మూడు ఉండాలా తీసాను ఇది తీసాను नीराञ्जनं दर्शयामि ॐ कर्पूरगौरं करुणावतारं संहारहारं भुजगेन्द्रहारं सदा वसन्तं हृदयानन्दे भवं भवानीं सहितं नमामि दुर्गा परमेश्वरी हिरण्यनाथं